दशकं 23 प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यदितसर्गविवृद्धिकामः आविर्बभूवि तदा लसदष्टबाहुः तस्मै वरं ददिततां च वधूमसिक्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्पृशिरनुग्रहमेव मेने षष्ठ्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहितृसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरण्वभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णारूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवर्णचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात् त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविनयाय भवत्प्रणुन्नः नूनं सरोप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदं ते त्वत्सेवनेन दितिरिन्द्रवदोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्त्वव मां पवनालयेश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।